श्रीदक्षिणामूर्तिनवरत्नमालास्तोत्रम् मूले वटस्य मुनिपुङ्गवसेव्यमानम् मुद्राविशेषमुकुलीकृतपाणिपद्मम् मन्दस्मितम् मधुरवेशमुदारमाद्यम् तेजस्तदस्तु हृदये तरुणेन्दुचूडम् शान्तम् चन्द्राभिरामाननम् चन्द्रार्कोपमकान्तिकुण्डलधरम् शुकम् वीणां पुस्तकमक्षसूत्रवलयं व्याख्यानमुद्राम् करैर्भिर्बाणम् कलये हृदा मम सदा शास्तारमिष्ठार्तदम् कर्पूरगात्रमरविन्ददलाय ताक्षम् कर्पूरशीतलहृदम् करुणाविलासम् चन्द्रार्थशेखरमनन्तगुणाभिराममिन्द्रादिसेव्यपदपङ्कजमीशमीडे द्युद्रोरधस्त्वर्णमयासनस्थम् मुद्रोल्लसद्बाहुमुदारकायम् सद्रोहिणीनाथकलावतंसम् भद्रोदीम् कञ्चन चिन्तयामः उद्यद्भास्करसन्निभम् त्रिनयनं श्वेताङ्गरागप्रभं बालं मौञ्झिदरम् प्रसन्नवदनं न्यग्रोधमूले स्थितम् पिङ्गाक्षम् मृगशापकस्थितकरम् सुब्रह्मण्यसूत्रकृतीम् भयहरं नामभयप्रदम्बयहरम् श्रीदक्षिणामूर्तिकम् श्रीकान्त द्रुहीणोपमन्युतपनस्कन्देन्द्रनन्द्यादयः प्राचीना गुरवोऽपि यस्य करुणालेशाद्गता गौरवम् तम् सर्वादिगुरुम् मनोज्ञवपुषम् मन्दस्मितालङ्कृतम् चिन्मुद्राकृतिमुग्धपाणिनलिनम् चित्तम् शिवम् कुर्महे कपर्दिनम् चन्द्रकलावतंसम् त्रिनेत्रमिन्दुप्रतिमाक्षिताज्ज्वलम् चतुर्भुजं ज्ञानदमक्षसूत्रपुस्ताग्निहस्तं हृदि भावयेच्छिवम् वामेरूपस्थितां गिरिसुतामन्योन्यमालिङ्गितां श्यामामुत्पलधारिणीं शशिनिभां चालोकयन्तं शिवम् आश्लिष्टेन करेण पुस्तकमथोकुम्भं सुधापूरितम् मुद्रां ज्ञानमयीं दधानमपरैर्मुक्ता क्षमालं भजे वटतरुनिकटनिवासं पटुतरविज्ञानमुद्रितकराब्जं कञ्चनदेशिकमान्द्यं कैवल्यानन्दकन्दलं वन्दे इति श्रीदक्षिणामूर्तिनवरत्नमालास्तोत्रम्